नमस्कारः मित्राणि, सर्वेभ्यः कार्तीकसोमवासरस्य शुभाशयाः। अद्य कार्तीकमासस्य अन्तिमसोमवासरः, अतः अद्य वयं जगतः मातापितरौ पार्वतीपरमेश्वरौ स्मरामः, नमामः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वागर्थौ इव शब्दार्थौ इव सम्पृक्तौ अविनाभावेन मिलितौ जगतः पितरौ लोकस्य माता पितरौ पार्वती परमेश्वरौ उमामहेश्वरौ वागर्थप्रतिपत्तये शब्दार्थबोधाय वन्दे अहं नमामि इत्यर्थः। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।